ओम श्री जगदम्बार्पणमस्तु इति श्रीमूकपञ्चशती स्तुतिशतकम्। आधुन्वन्ते तरलनयनैराङ्गजीं वैजयन्तीम् आनन्दिन्ये निजपदजुषाम् आतकाञ्चीपुराये आस्माकीनं हृदयमखिलैर् आगमाणां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्ये पाण्डित्यं परमेश्वरी स्तुतिविदौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि कुम्भनानि विगळद् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिपुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि निदरां त्वत्पादसेवादरग तापिञ्चस्तबकद्विषेद्धनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमो मुषे पुररिपोः वामाङ्कसीमाजुषे तं पातीरमुपेयुषे कवयतां जिह्वाकुटिं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परं ज्योतिषे ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्बकम् सिन्दूरन्ति च ये पुरन्द्रवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममे पायासुः परमेश्वर प्रणयिनी पादोद्भवाः पांसवग कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामार्यैरनुरागसिन्धुमधिकं कल्लोलितं कुर्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीन पराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसगोधरस्मितरुचि प्रक्षालिता शान्तरां वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनामानने सीमा शून्यकवित्ववर्षजननी या कापि कादम्बिनी माराराति मनोविमोहनविदौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पतां प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्ना सङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् कालिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्द्राहीनतमालनीलसुषुमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छित कचैः ताम्रारविन्देक्षणैः
माता संश्रयतां मनो मनसि च प्रागल्प्य नाडिन्दमैः कम्पातीरचरैर्घनस्तनभरैः पुण्यांकुरैः शाङ्करैः नित्यं निश्चलतां वुपेत्य मरुतां रक्षाविधिं पुष्णति तेजसञ्चयपाटवेन किरणा उष्णद्युतेर्मुष्णति काञ्ची मध्यगतापि दीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां शयैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोर्नेत्रद्विषापत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्ची मध्यमहामणिर्विजयते काचित् कृपा कन्दली राकाचन्द्रसमानकान्तिवदना नाकादिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सतां एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुकेलनं वितनुते नैश्चल्यमाबिभ्रति कम्पायास्तटसीं निकापि तटिनी कारुण्यपातो मयि ऐक्यं येन विरच्यते हरतनो दम्भावपुम्भाविके रेखायत्कचसीं निशेखरदशां नैषाकरि गाहते औन्नत्यं मुहुर्येति येन स महान् मीनासकः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव दाम्ना वयम् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोः बाहोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीम्नि चकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः कण्डं चान्द्रमसंवतं समनिशं काञ्चीपुरे केलनं कालायश्च वितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्मनकम्पचं स्तनभरं जङ्गास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेत् अम्बिके तन्वाणं निजकेलिसौदसरणिं नैसर्गिकीनां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहो वञ्चन चुञ्चु किञ्चन भजे काञ्चीपुरी मण्डनं पर्यायच्च विपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौदाकरीं चातुरीं
चूडालङ्क्रियमानपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्याञ्चिता काञ्ची सीमनि कामिनी विजयते काचित् जगन्मोहिनी यस्मिन्नम्ब भवत्कटाक्षरजनी मन्देऽपि मन्दस्मित ज्योत्स्ना संस्नपिता भवद्यभिमुखी तं प्रत्यगो देहिनम् द्राक्षामाक्षिकमाधुरी मदभर व्रीडाकरी वैकरी कामाक्षी स्वयमातनोत्यभिश्रुतिं वामे क्षणेव क्षणं कालिन्दी जलकान्तयस्मितरुचि स्वर्वाहिनी पातसी प्रौढध्वान्तरुचस्फुटाधरमगो लौहित्यसन्ध्योदये माणिक्योपलकुण्डलां शुशिकिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षि राजन्ति ते कलकलरणत्काञ्ची काञ्ची विभूषणमालिका कचभरलसञ्चन्द्रा चन्द्रावतंसधर्मिणी कविकुलगिरश्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिः मूर्तिर्मनोभवजिद्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्ची भूषे कटाक्षतरङ्गितम् बरिमरितसरित्कूलः नीलोत्पलप्रभया भया नतजनतमः कण्डी तुण्डीरसीम्नि विजृम्भते अचलतपसां एकः पाकः प्रसूनशरासन प्रतिभटमनोहारी नारी कुलैकशिखामणिः मधुरवचसो मन्दस्मेरा मतङ्गजगामिनः तरुणिमजुषस्तापिञ्चाभागा तमः परिपन्तिनः कुचभरणताः कुर्युः भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्ची बाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडा चूडालकुन्तलबन्धुराः रुचिररुचिभिः तापिञ्च श्रीप्रपञ्चनचुञ्चवः पुरविजयनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्ची लीलाविदो कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविदये भूयासुः मे कुरङ्गविलोचनाः कुसुमविशिखारातेः अक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्डाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानाम् अरुन्धुदशेखराः नयनसरणेर्निधीयांसः कथानुभवन्ति मे
तरुणजलदश्यामाः शम्भोस्तपफलविभ्रमाम् अचरममिषं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसामन्नं किन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने शङ्क्रं येहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैर्धनैरुदरं बरिः तरुणकरुणे तन्द्राशून्ये तरङ्गयलोचने नमति मयि ते किञ्चित् काञ्चीपुरिमणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत्करुणानटी विहरणकला गेहं काञ्चीपुरिमणिभूषणं जगति महतो मोहव्याधेर्नृणां परमौषधं पुरहरदृशां सापल्यं मे पुरः परिजृम्भतां मुनिजनमनोधाम्ने धाम्ने वचोमयजाह्नवी हिमगिरितटप्राग्भारायाक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन कृतयसरसक्रीडा सौदाङ्गनाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरीपूरं पारं भवाक्यपयोनिदेहे सुचरितफलं काञ्चीभाजो जनस्य पचेलिमं हिमशिखरिणो वंशस्यै एकं वतं संवुपास्महे प्रणमनदिनारम्भे कम्पानदी सकितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढप्रोद्यत् कविद्वकुमुद्वतीं नयति तरसा निद्रा मुद्रां नकेश्वरकन्यकीं शमितझडिमारम्भा कम्पातटी निकटेचरी निहतधुरितस्तोमा सोमार्धमुद्रितकुन्तला पलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु दिशनापीढ्या जाढ्यादिर्येककथं त्वया कुमुदसुषमा मैत्री पात्रीवतं सितकुन्तलां जगति शमितस्तम्भां कम्पानदीनिलयामसौ श्रयति हि गलत्तन्द्रा चन्द्रावतं सधर्मिणीं परिमलपरिपाकोद्र्येकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैधी भावं शशिन्यरुणातपम् अपि च जनयन् कम्पोगो लक्ष्मीमनम्भुनि कोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुर्वामोत् सङ्गस्थलेन रसञ्चया सरसकविता भाजा काञ्चीपुरोदरसीमया तटपरिसरैर्निहाराद्रिर्वचोभिरकृद्रिमैः किमिव न तुलामस्मच्चेतो महेश्वरि गाहते नयनयुगलीमास्माकीनां
कथानुफले ग्रहीं विदधति गतो व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशाना घनस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतं स्तुरन्दराः मनसि जयशः पारम्पर्यं मरन्दजरीकिरां कविकुलगिरां कन्धं कम्पानदीतटमण्डनं मधुरललितं मत्कं चक्षुर्मनीषि मनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमोलीलां नीलारविन्दविलोचनां दहनविलसत्पालां श्रीकामकोटिमुपास्महे करद्रुतलसच्चूलां कालारिचित्तहरां परां मनसिजकृपालीलां लोलालकामलिके क्षणां कलालीलाशाला कविकुलवचैः कैरववनी शरज्योत्स्नाधारा शशधरशिशुश्लाघ्यमुकुटी पुनीते नः कम्पा पुलिनतटसौहार्दतरला कदा चक्षुर्मार्गं कनकगिरिदानुष्कमहिषी नमस्तानं रेभ्यः स्तनघरिमगर्वेण गुरुना दधान्नेभ्यश्चूडाभरणममृतस्यन्ति शिशिरं सदा वास्तव्येभ्यः सविदभुवि कम्पाख्यसरितो यशो व्यापारेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ती काचिन्मरकतरुचेनाकिमुकुटी कदम्भं चुम्बन्ती चरणनकचन्द्रांशुपटलैः तमो मुद्रां विद्रावयतु मम काञ्चीनिलयना हरोत्सङ्गश्रीमन् मणिगृहमहाधीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारेस्तारल्यं मनसि जनयन्ति स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाढिण्डीरश्रीः स्मितरुचिषु धुण्डीरविषयं परिष्कुर्वान्नसौ परिहसितनीलोत्पलरुचिः स्तनाभ्यामानम्रा स्तबकयतु मे काङ्क्षिततरुं दृशामैषान्नीनां सुकृतफलपाण्डित्यगरिमा कृपाधाराद्रोणी कृपनिधिशनानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोतं सकलिका परा काञ्चीलीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेशां विषमशरवीरध्वजपटी
सखी कम्पानद्याः पदहसितपातो जयुगली पुरान्नीपायान्नग पुरमतनसाम्राज्यपदवी दरिद्राणां मध्ये दरदलिततापिञ्च सुषमागां स्तनाभोगक्लान्ताः तरुणहरिणाङ्काङ्गितकचाः हराधीनान्नाना विबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्ते मा त्वयि मम गिरां देवि मनसः नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणाते कामाक्षि भ्रमरसुषमा शिक्षणगुरुः कटाक्षव्याक्षेपः मम भवतु मोक्षाय विपदां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरिद्वीची नीची करणपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरस्तान् मम रुजां प्रचारस्ते कम्पा तटविहृतिसम्पादिनि दृशोः इमां याज्ञामूरी कुरु सपदि धूरी कुरु तमः परीपाकं मत्कं सपदि बुधलोकं च नय माम्